नमस्काराः। अद्य वैयाकरणभूषणसारस्य धात्वर्थप्रकरणे ऊनविंशः पाठः। मार्च् मासस्य 21 दिनाङ्कः। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते। भूषणसारस्य धात्वर्थप्रकरणे आदौ कश्चन भागः अधीतः। तत्र प्रथमकारिकया फलव्यापारयोर्धातुः इति आश्रयेत तिङस्मृताः फले प्रधानं व्यापारः तिङर्थस्तु विशेषणम् इति वैयाकरणसिद्धान्तम् उक्त्वा अग्रे तस्य साधनार्थं प्रयतन्ते भट्टोजिदीक्षिताः। तत्र इदानीं भावनायाः आख्यातार्थत्व निराकरणं भावनायाः धात्वर्थत्व साधनं मीमांसकानां मते फलमात्रं धात्वर्थः भावना आख्यातार्थः इति वदन्ति। तन्निराकृत्य भावनायाः धात्वर्थत्वं साधयितुं प्रयत्नः क्रियते। तत्र केचन उपायाः दृष्टाः अस्माभिः। फलमात्रस्य धात्वर्थत्वे ग्रामो गमनवान् इति प्रयोगापत्तिः। यतोहि गमनम् इति भावार्थकः प्रत्ययः, भावो नाम धात्वर्थः। यदि फलमात्रं धात्वर्थः तर्हि गमनम् इत्यस्य संयोगः इत्येव अर्थः स्यात्। स च संयोगः ग्रामे अपि अस्ति इत्यतः ग्रामो गमनवान् इति प्रयोगः स्यात्। वस्तुतस्तु फलं तदनुकूलव्यापारश्च धात्वर्थः इति स्वीक्रियमाणे गमनम् इत्यस्य उत्तरदेशसंयोगानुकूलः व्यापारः अर्थः स च ग्रामे नास्ति चैत्रे एव अस्ति इत्यतः चैत्रो गमनवान् इत्येव प्रयोगः, न तु ग्रामो गमनवान् इति। किञ्च नव्यमीमांसकैश्चिरुच्यते फलव्यापारौ धात्वर्थः किन्तु व्यापारानुकूला कृतिः कृतिरूपा भावना प्रत्ययार्थः। यथा नैयायिकाः तथा केचन नव्यमीमांसकाः अपि कथयन्ति आख्यातार्थस्य भावनायाः प्राधान्यम् इति चेत् शक्तिद्वयकल्पने गौरवं धातोः कस्मिंश्चित् व्यापारे अर्थात् शरीरनिष्ठव्यापारे धातोः शक्तिः, पुनः आत्मनिष्ठव्यापारे अथवा कृत्यां आख्यातस्य शक्तिः इत्यादि उभयत्र शक्तिकल्पने गौरवं। तदपेक्षया सर्वविधोऽपि व्यापारः धातोरेव इति कथने लाघवम् इति वैयाकरणमतम्। किञ्च मीमांसकैः न्यायद्वयम् आश्रित्य भावनायाः आख्यातार्थत्वं साध्यते। एकं तु प्रत्ययार्थप्राधान्यन्यायः। प्रकृतिप्रत्ययौ सहार्थं ब्रूतः तत्र प्रत्ययार्थः प्रधानम् इति न्यायः तैरुच्यते। किन्तु अस्य न्यायस्य अङ्गीकारे पक्ववान् इत्यस्य पाकं कृतवान् इति विवरणं दीयते। तत्र प्रत्ययार्थस्य प्राधान्यत्वात् पाकम् इत्यत्र पदस्य अम् प्रत्ययस्य अर्थः कर्म तस्य प्राधान्यं भवति पाकम् इत्यत्र। कृतवान् इत्यत्र तु क्तवतु प्रत्ययार्थः कर्ता प्रधानः भवति। एवं कर्म कर्ता तत्र पक्ववान् इत्यत्र प्रकृतिभागस्य अर्थः कर्म, प्रत्ययभागस्य अर्थः कर्ता। परस्परम् अन्वयः कथम्? यत्र परस्पर अन्वयः भवति तत्रैव अयं प्रधानः अयं गौणः इति वक्तुं शक्यते। प्रकृत्यर्थस्य प्रत्ययार्थस्य च परस्परम् अन्वयस्यैव अभावे प्राधान्यनिर्णयस्तु सर्वथा न सम्भवति। अतः अयं न्यायः न युज्यते एव। स तु वस्तुतः औत्सर्गिकः विशेष्यत्वादिना बोधस्तु व्युत्पत्त्यनुरोधेन इति दृष्टम्। येषां यथा व्युत्पत्तिः तथा बोधः भवति। यथा तार्किकानां प्रथमान्तमुख्यविशेष्यकः बोधः, एवं वैयाकरणानां व्यापारमुख्यविशेष्यकः बोधः। लक्षणाविचारे तार्किकाणां लक्ष्यतावच्छेदकप्रकारकः बोधः, आलङ्कारिकाणां तु शक्यतावच्छेदकप्रकारकः बोधः इत्येवं बोधे
विशेष्यत्वादिकं तु व्युत्पत्त्यनुरोधेन भवति। अतः तत्र प्रत्ययार्थप्राधान्यन्यायः पुरस्कर्तुं न शक्यते। अत एव पाणिनिना अपि प्रधानप्रत्ययार्थवचनम् अर्थस्यान्यप्रमाणत्वात् अशिष्यं प्रधानप्रत्ययार्थवचनं न वक्तव्यम् अथवा वक्तुं न शक्यते, यतोहि अर्थः अन्यप्रमाणकः, अन्येन प्रमाणेन लोकव्यवहारेण सिद्ध्यति, व्युत्पत्त्या सिद्ध्यति, न तु शास्त्रेण इति। अपरः न्यायः तैः उच्यते तदागमन्यायः। तदागमे हि तद्दृश्यते इति। आख्यातागमे भावनायाः प्राधान्येन प्रतीतिः, आख्याताभावे भावनायाः प्राधान्येन प्रतीतिः नास्ति इति ते दर्शयन्ति। यथा पचति इत्यत्र भवति, पाचकः इत्यत्र न भवति। किन्तु अयं न्यायः पक्वम् इत्यादिषु अतिव्याप्तः। आख्यातस्य अभावेपि भावनायाः प्राधान्येन प्रतीतिः तत्र दृश्यते। पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि, किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि। एवमेव कृत् प्रत्ययाः कारकार्थेषु भवन्ति। यथा कर्मणि कर्मार्थे कार्यम् इति ण्यत् प्रत्ययः, पचनीयम् इति अनीयर् प्रत्ययः इत्येवम् अन्येपि प्रत्ययाः सन्ति कर्मार्थे। करणार्थे ज्योतिष्टोमेन यजेत इत्यादिषु यजेश्च करणे इति करणार्थे प्रत्ययाः सन्ति। एवं सम्प्रदाने अधिकरणे विविधेषु कारकार्थेषु प्रत्ययाः विधीयन्ते। यदि क्रियात्वं नास्ति, यदि धातोः भावनार्थकत्वं नास्ति, तर्हि एतेषां प्रत्ययानां सम्भव एव नास्ति। यतोहि कारकाणां क्रियायाम् एव अन्वयः, परस्पर अन्वयः नास्ति इति नियमः। क्रियात्वमेव अवच्छेदकं, कारकान्वयितावच्छेदकं। तथा सति क्रिया यदि नास्ति, यदि क्रिया भावना वाच्या नास्ति, तर्हि कथं वा एते प्रत्ययाः भवेयुः। लिङ्गसङ्ख्यानुरोधात् कर्तुः वाच्यत्वम् आवश्यकम् इति चेत् तत्र वदन्ति कृदन्तेषु लिङ्गान्वयः अस्ति। पक्ववान् पक्ववती पक्ववत् एवं संख्यान्वयः दृश्यते। अतः कर्तुः वाच्यत्वम् आवश्यकं, भावना आक्षेपाल्लभ्यते इति। किन्तु अयमेव वादः आख्याते नाम तिङन्तेपि वक्तुं शक्यते। आख्यातेपि संख्यान्वयः भवति, संख्यान्वयः कर्तरि एव भवति। अतः कर्तुः वाच्यत्वम् अङ्गीकर्तव्यं स्यात्। मीमांसकैस्तु नाङ्गीक्रियते। एवमेव कृदन्तेषु न केवलं लिङ्गसङ्ख्यान्वयः कालकारकान्वयोऽपि अस्ति। यथा पक्ववान् इत्यत्र कर्तृकारकस्य एवं कालस्य अन्वयः भावनायां भवति। अतः भावनायाः अपि वाच्यत्वम् अङ्गीकर्तव्यम्। अर्थात् उभयत्र तिङन्ते कृदन्ते स्थितिः भिन्ना नास्ति। यथा कर्तरि केषाञ्चित् अन्वयः एवं भावनायामपि केषाञ्चन धर्माणाम् अन्वयः भवति। अतः उभयत्रापि भावनायाः कर्त्रादीनां च वाच्यत्वम् अपेक्ष्यते। तत्र उभयसाधारण्येन यत् धातुः अस्ति, अतः पचति इत्यत्र अपि धातुः अस्ति, पक्वम् इत्यत्रापि धातुः अस्ति, पक्ववान् इत्यत्र सर्वसाधारण्येन धातोः एव भावनावाचकत्वं स्वीकर्तव्यम् इति वैयाकरणानां मतम्। किञ्च भावनायाः वाच्यत्वे हरिणात्रातः इत्यादिषु समासः न स्यात्। कर्तृकरणे कृता बहुलम् इत्यनेन कर्तुः करणस्य च समासः विधीयते। क्रियायाः अवाच्यत्वे एतेषां कारकत्वं नास्ति। कारकत्वाभावे परस्पर अन्वयः न भवति, क्रियायामेव अन्वयः। अतः समासः न स्यात्। सामर्थ्यं नास्ति इत्यतः समासः न स्यात्। अध्याहृतक्रिया अगतिकगत्या दध्योदनः इत्यादिषु एव अङ्गीक्रियते। अत्र तु साक्षात् अन्वयसम्भवे तस्य अङ्गीकारः अन्याय्यः इत्यादि प्रतिपादितम्। अपि च भावनायाः तिङर्थत्वे निजन्तप्रयोगेषु अनुपपत्तिः दर्शिता। घटं भावयति इतिवत् घटो भवति इत्यत्रापि द्वितीया स्यात्। यतोहि यदि भावना आख्यातार्थः तर्हि धात्वर्थाश्रयः कर्म, धात्वर्थः फलम्, उत्पत्तिः। यथा भावयति इत्यत्र अस्ति तथा भवति इत्यत्रापि उत्पत्तिरूपं कर्मत्वं
घटे अस्ति इत्यतः द्वितीया स्यात्। कर्तृसंज्ञया कर्मसंज्ञायाः बाधा इति चेत् कर्तृसंज्ञा कथमुच्यते? वैयाकरणमते धात्वर्थ व्यापाराश्रयत्वं कर्तृत्वं, मीमांसकमते आख्यातार्थ व्यापाराश्रयत्वं कर्तृत्वम् इत्युक्ते देवदत्तः विष्णुमित्रेण पाचयति अथवा विष्णुमित्रेण गमयति इत्यादि निजन्तप्रयोगेषु प्रयोज्यकर्तुः कर्तृत्वं न स्यात्। यतोहि तत्र आख्यातेन प्रयोजकव्यापारः एव उच्यते। प्रयोज्यव्यापारस्य अवाच्यत्वे तस्य कर्तृत्वं न स्यात्। यद्यपि व्यापारद्वयम् आख्यातार्थः इति स्वीक्रियते, प्रयोजक प्रयोज्य उभयोर्व्यापारः, व्यापारद्वयम् आख्यातार्थः तेन उभयोः कर्तृत्वम् इति स्वीक्रियते चेदपि देवदत्तः विष्णुमित्रेण ग्रामं गमयति इत्यादिषु गमिधातु निरूपितं कर्तृत्वं विष्णुमित्रस्य न स्यात्, एवञ्च ग्रामस्य गमिधातु निरूपितं कर्मत्वं न स्यात्। तथा यदि नास्ति तर्हि गत्यर्थकर्मणि द्वितीया चतुर्थ्यौ इति सूत्रेण गत्यर्थकर्मणः चतुर्थी विभक्तिः ग्रामाय गमयति इति न स्यात् इत्येवं बहुविधाः दोषाः तत्र प्रदर्शिताः। किञ्च आख्यातशून्ये कर्तृत्वं न स्यात्। यथा देवदत्तः पक्ता इत्यस्ति, तत्र पक्ता इत्यत्र देवदत्तस्य कर्तृत्वं कथं? यस्मिन् प्रयोगे तिङ् आख्यातः दृश्यते तत्र तदर्थ आख्यातार्थव्यापाराश्रयस्य कर्तृत्वं भवति। यत्र तु आख्यातः नाम तिङ् प्रत्ययः नास्ति तत्र कर्तृत्वं न स्यात्। इत्येवं प्रकारेण बहवः दोषाः प्रदर्शिताः भावनायाः धात्वर्थत्व अस्वीकारे। अग्रे पठामः। सूत्र अनुपपत्तिमपि मानत्वेन प्रदर्शयन् उक्तार्थस्य स्व उत्प्रेक्षितत्वं निरस्यति। किञ्चेति किङ्कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि किञ्च क्रियावाचकतां विना धातुत्वमेव न इति कारिकायाः द्वितीयार्थः। तत्र सूत्र अनुपपत्तिं वस्तुतस्तु मीमांसकैः किमुच्यते, यास्कवचनं प्रामाण्येन स्वीक्रियते, भावप्रधानम् आख्यातं, तत्र महर्षिवचनं प्रमाणमस्ति इति। अत्रापि महर्षिवचनं नाम पाणिनेः सूत्रमपि प्रामाण्येन वर्तते इति इदानीं प्रदर्शयति। सूत्र अनुपपत्तिं भावनायाः तिङर्थत्वे इदं सूत्रम् अनुपपन्नं स्यात् इति सूत्र अनुपपत्तिम् अपि मानत्वेन प्रदर्शयन्, मानत्वेन नाम प्रमाणत्वेन प्रदर्शयन् उक्तार्थस्य भावना धात्वर्थः न तु आख्यातार्थः इति उक्तस्य अर्थस्य स्व उत्प्रेक्षितत्वं, स्व नाम भट्टोजीदीक्षितः, तेन उत्प्रेक्षितम् आधुनिक उत्प्रेक्षितः अर्थः न तु पुरातनैः महर्षिभिः कथितः इति स्व उत्प्रेक्षितत्वं निरस्यति, निराकरोति। किञ्चेति किञ्च क्रियावाचकतां विना धातुत्वमेव न इति कारिकायाः उत्तरार्धमस्ति। तत्र धातुसंज्ञाविधायकं सूत्रं भूवादयो धातवः इति। तत्र भूश्च वाश्च इति द्वन्द्वः। भूवादयः इत्यस्ति सूत्रं भू वा आदयः धातवः। कः अर्थः? भूश्च वाश्च भूवौ धातुद्वयं निर्दिष्टमस्ति। सामान्यतः भ्वादयः इति उच्यते, अर्थात् भू इत्यारभ्य पठिताः भादयः, किन्तु सूत्रमस्ति भूवादयः। तत्र भू वा इति धातुद्वयमस्ति। भूश्च वाश्च भूवौ, भूवौ आदि येषां ते भूवादयः ते धातवः इति सूत्रार्थः। आदिशब्दयोः व्यवस्था प्रकारकवाचिनोः एकशेषः। तत्र आदि इत्यत्र आदिशब्दद्वयमस्ति। आदिश्च आदिश्च आदि, आदिश्च आदिश्च आदि। ततो भूवौ आदि येषां ते भूवादयः। तत्र आदिशब्दद्वयमस्ति। कः अर्थः? व्यवस्था प्रकारवाचिनोः एकशेषः इत्युक्तम्। व्यवस्था नाम आर्डर्।
भू इत्यारभ्य ये पठिताः भू इति प्रथमः एध इति द्वितीयः स्पर्ध इति तृतीयः एवं धातुपाठस्य क्रमे क्रमः व्यवस्था इत्यनेन क्रमः उच्यते अतः धातुपाठे भू इत्यारभ्य ये शब्दाः पठिताः भूः आदिः येषाम् आदिः नाम प्रथमः द फर्स्ट अतः सेकेंड थर्ड इत्येवं ये पठिताः ते भूवादयः प्रकारवाचिनोः प्रकारः इत्यत्र टैप् इत्यर्थः टैप् नाम तत् सदृशाः वा प्रकारकाः नाम वा सदृशाः सादृश्यं कथं क्रियावाचकत्वेन तदेव उच्यते आदिशब्दयोः व्यवस्था प्रकारकवाचिनोरेकशेषः आदिश्च आदिश्च आदी ततो भूवौ आदि येषां ते भूवादयः कः अर्थः भूप्रभृतयः भू इत्यारभ्य क्रमेण पठिताः वा सदृशाः धातवः इत्यर्थः धातुः धातुसंज्ञा विधायकं तत् सूत्रं भूवादयो धातवः के धातवः भूप्रभृतयः भू इत्यारभ्य क्रमशः पठिताः वा सदृशाश्च ये सन्ति ते एव धातवः सादृश्यं नाम किं कथं सादृश्यं तच्च क्रियावाचकत्वेन सादृश्यं तथा च क्रियावाचकत्वे सति भ्वादिगणपठितत्वं धातुत्वम् इति पर्यवसन्नम् so the actual definition of a dhatu is that which is a kriyavachaka that which expresses an action and is counted in the vadigana it is listed in that gana so which is both conveying the kriya and being included in that list is both essential for something to be considered a dhatu अत्र क्रियावाचित्वमात्रोक्तौ किमर्थम् एवं वक्तव्यं क्रियावाचकत्वं धातुत्वम् इति वदामः ये क्रियां बोधयन्ति ते सर्वे धातवः इति चेत् अत्र क्रियावाचित्वमात्रोक्तौ वर्जनादिरूपक्रियावाचके हिरुक् नाना इत्यादौ अतिव्याप्तिः वर्जनादिरूपक्रियावाचके हिरुक् नाना इत्यादि अव्ययानि सन्ति वर्जयित्वा इत्यर्थः वर्जनं नाम क्रिया to leave aside something or to separate something to leave out something ityarthah अतः वर्जनादिरूपक्रियावाचके हिरुक् नाना इत्यादौ अतिव्याप्तिः so if you just say क्रियावाचित्वं धातुत्वं तदा एतेषामपि धातुत्वं स्यात् एते भादिगणे न पठिताः किन्तु क्रियावाचकाः सन्ति अतः अत्र क्रियावाचित्वमात्रोक्तौ वर्जनादिरूपक्रियावाचके हिरुक् नाना इत्यादौ अतिव्याप्तिः इति भ्वादिगणपठितत्वम् उक्तम् अत एव द्वितीयः अपि नियमः क्रियावाचकत्वं स्यात् भ्वादिगणपठितत्वमपि स्यात् इत्यादौ अतिव्याप्तिः इति भ्वादिगणपठितत्वम् उक्तम् तावन्मात्रोक्तौ च अस्तु तर्हि क्रियावाचकत्वम् इत्येव मास्तु भ्वादिगणपठितत्वं धातुत्वम् इत्येव वदामः so then let's remove kriyavachaka let's then just say whatever is counted or listed among the bhadigana is a dhatu bhadigane ye shabdaah pathitaah te sarve dhatavah iti vadamah iti chet tavanmatroktau cha aha tavanmatroktau nama bhadigana pathitatvam bhadigana pathitatvam dhatutvam ityetavanmatroktau किं भवति सर्वनामाव्ययादीनां यावादीनां प्रसंगतः न हि तत्पाठमात्रेण युक्तमित्याकरे स्फुटम् अत्र दोषः अस्ति स्फुटम् इति स्यात् किं भवति सर्वनाम अव्ययादीनां यावा आदीनां प्रसंगतः न हि तत्पाठमात्रेण युक्तम् तत्पाठमात्रेण भ्वादिगणपठितत्वं धातुत्वम् इत्येव तावन्मात्रेण न युक्तम् किमर्थं सर्वनामाव्ययादीनां यावादीनां प्रसंगतः सर्वनाम पदानि सन्ति यथा यद् शब्दः अस्ति त्यद् तद् यद् एतद् तस्य स्त्रीलिङ्गे प्रथमैकवचने या इति रूपं या देवी सर्वभूतेषु इत्यादिषु या इति रूपम् या प्रापणे इति धातुरपि अस्ति याति यातः यान्ति
इदानीं तथैव अव्ययादीनां वा गतिगन्धनयोः इति धातुः अस्ति वाति वायुः वाति वाति वातः वान्ति इति वा धातुः विकल्पार्थकः वा शब्दोऽपि अस्ति एतत् तद् वा इति विकल्पार्थे अपि वा शब्दः अस्ति इदानीं यदि भ्वादिगणपठितत्वं धातुत्वं तर्हि या इति वा इति च धातुगणे पठ्यते धातुपाठे अस्ति तर्हि यच्छब्दस्य स्त्रीलिङ्गे प्रथमैकवचने या इति भवति किल तस्यापि धातुत्वं स्यात् एवमेव विकल्पार्थकस्य वा शब्दस्यापि धातुत्वं स्यात् गणपठितत्वमात्रोक्तौ सर्वनाम अव्ययानामपि धातुत्वं स्यात् अस्तु धातुत्वम् अस्ति चेत् कः दोषः तथा च याः पश्यसि इत्यादौ आतो धातोः इति आकारलोपापत्तिः आकारान्तः यः धातुः तदन्तस्य भस्य अङ्गस्य लोपः स्यात् इति सूत्रार्थः आतो धातोः आकारान्तः धातुः तदन्तस्य अङ्गस्य लोपः याः पश्यसि या शस् इत्यस्ति शसि अस् इति शिष्यते या अस् इति स्थिते भसंज्ञा अस्ति आकारान्तः धातुः एतत्तु स्त्रीलिङ्गस्य रूपं स्मर्तव्यं न तु धातोः या इति यच्छब्दस्य स्त्रीलिङ्गस्य द्वितीया विभक्तौ बहुवचने या अस् इति स्थिते यदि अस्य धातुत्वम् अस्ति भ्वादिगणपठितत्वम् अस्ति इत्यतः यदि धातुत्वम् अङ्गीक्रियते तर्हि अत्र आकारलोपप्रसङ्गः ननु लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणात् न सर्वनाम्नो ग्रहणं तस्य लाक्षणिकत्वात् इत्यतः आह वेत्यादि कश्चन न्यायः अस्ति अथवा परिभाषा लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणं प्रतिपदोक्तम् इत्युक्ते स्वतः सिद्धं किञ्चित् रूपम् लाक्षणिकं नाम शास्त्रेण निष्पन्नम् अत्र पश्यामः या इति यः धातुः अस्ति या प्रापणे इति सः प्रतिपदोक्तः सो इट इज ओरिजिनली स्टेटेड एज या किन्तु सर्वनाम या इति यदस्ति तत्तु लाक्षणिकं यद् इति प्रातिपदिकं तस्मात् त्यदादीनामः इत्यनेन अत्वं विधीयते पुनश्च अजाद्यतष्टाप् इत्यनेन टाप् प्रत्ययः विधीयते ततः या इति निष्पद्यते अतः अत्र नाम स्त्रीलिङ्गे या इति उच्यते तत्र या रूपं लाक्षणिकं नाम लक्षणेन शास्त्रेण निष्पन्नं या प्रापणे इत्यत्र तु प्रतिपदोक्तम् अनया परिभाषया लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणम् इति परिभाषा अस्ति अतः या इति धातुपाठे कस्य ग्रहणं या इति प्रतिपदोक्तस्य ग्रहणं भवति वा लाक्षणिकस्य ग्रहणं भवति वा इति चेत् प्रतिपदोक्तस्यैव ग्रहणं भवति अतः सर्वनाम्नः ग्रहणं न भवति चिन्ता नास्ति इति चेत् अत आह वेत्यादि सर्वनामाव्ययादीनां या वादीनां प्रसङ्गतः ननु लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणात् न सर्वनाम्नः ग्रहणं तस्य लाक्षणिकत्वात् इत्यत आह वेत्यादि अव्यये वा इत्यादौ अतिप्रसङ्गः वा इत्यादौ तु अतिप्रसङ्गः अस्त्येव यतोहि वा इति धातुरपि प्रतिपदोक्तः अव्ययमपि प्रतिपदोक्तं सो इट इज नॉट अ डिराइव्ड फॉर्म लाइक या इत्यस्य लाक्षणिकत्वेपि वा विकल्पार्थे वा इति यद् अव्ययं प्रयुज्यते तत्तु प्रतिपदोक्तमेव अव्यये वा इत्यादौ अतिप्रसङ्गः तादृशस्यैव गणे पाठेन निर्णय असम्भवात् सो अत्र लक्षणप्रतिपदोक्तन्यायः प्रयोक्तुं न शक्यते तथा च विकल्पार्थकः वाति इति प्रयोगः स्यात् वाति इत्यस्य कः अर्थः वायुः वाति गच्छति अथवा गन्धं वहति इत्यर्थः किन्तु विकल्पार्थे अपि वाति इति प्रयोगः स्यात् यदि अस्य अव्ययस्य धातुत्वं तथा च विकल्पार्थकः वाति इति प्रयोगः स्यात् इति भावः न च गतिगन्धनाद्यर्थनिर्देशः नियामकः
गण धातुपाठे अर्थस्तु निर्दिश्यते भूसत्तायाम् एधवृद्धौ एवं वा गतिगन्धनयोः इत्यस्ति। अतः गत्यर्थकस्य गन्धनार्थकस्यैव धातुत्वं विकल्पार्थः तत्र न निर्दिष्टः, अतः तस्य धातुत्वं नास्ति इति वक्तुं न शक्यते। न च गतिगन्धनाद्यर्थनिर्देशः नियामकः, तस्य अर्थ अनादेशनाद् इति भाष्यपर्यालोचनया आधुनिकत्वलाभात्। धातुपाठे अर्थनिर्देशः आधुनिकः इति सिद्धान्तः। धातुपाठः पाणिनिना कृतः, सो द लिस्ट ऑफ धातुस् इज पाणिनीस्, किन्तु तत्र अर्थनिर्देशः यः अस्ति प्रसिद्धः, दीस् डेस् वी सी इट only with the अर्थनिर्देश भूसत्तायाम् एधवृद्धौ इत्यादि, सः अर्थनिर्देशः आधुनिकः इति अङ्गीकुर्वन्ति। आधुनिकः नाम पश्चात्कालिकेन केनचित् वैयाकरणेन कृतः, अत एव तदतिरिच्य अन्येष्वर्थेष्वपि धातूनां प्रयोगः अस्ति। अतः पाणिनिना क्वचिदेव अर्थनिर्देशः कृतः, सर्वेषां धातूनाम् अर्थनिर्देशः न कृतः इति सिद्धान्तः। तत्र भाष्यम् अपि अस्ति, अर्थ अनादेशनात्, अर्थस्य अनुक्तत्वाद् इत्यादि। अतः न च गतिगन्धनाद्यर्थनिर्देशः नियामकः, तस्य अर्थ अनादेशनाद् इति भाष्यपर्यालोचनया आधुनिकत्वलाभात्। अतः अर्थनिर्देशः नियामकः भवितुं नार्हति। वा इति गणे अस्ति चेत् तस्य धातुत्वम् इति स्यात्। तद्वारणार्थं किं क्रियते, क्रियावाचकत्वे सति गणपठितत्वं धातुत्वम् इति उभयमपि आवश्यकम्। यदि केवलं क्रियावचनत्वं धातुत्वम् इत्युच्यते तर्हि हिरुक् नाना इत्यादीनामपि धातुत्वं स्यात्। यदि भ्वादिगणपठितत्वं धातुत्वम् इति केवलम् उच्यते तर्हि या वा इत्यादीनामपि धातुत्वं स्यात्। उभयम् आवश्यकं, क्रियावचनत्वे सति भ्वादिगणपठितत्वं, तथा सति हिरुक् नाना इत्यादीनां न भवति, यतोहि ते गणे न पठिताः। या वा इत्यादीनामपि न भवति, यतोहि ते क्रियावाचकाः न इति अस्याः कारिकायाः अर्थः। सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत् पाठमात्रेण युक्तमित्याकरे स्फुटम्। आकरे नाम भाष्ये स्पष्टम् इत्यर्थः। भाष्ये भुवादयो धातवः इत्यत्र बहुधा चर्चां कृत्वा क्रियावचनाः क्रियावचनत्वे सति भ्वादिगणपठितत्वं धातुत्वम् इति निर्णीतम्। अत एव सिद्धान्तकौमुद्यामपि भुवादयो धातवः इत्यस्य अर्थकथने क्रियावाचिनः भ्वादयः धातुसंज्ञाः स्युः इत्युच्यते। उभयमपि अस्ति तत्र। तत्र न ज्ञायते कथं क्रियावाचिनः इति नास्ति, सूत्रे तु नास्ति, किन्तु भू वा इति धातुद्वयं तदर्थमेव निर्दिष्टं। नो चेत् केवलं भ्वादयः धातवः, भू इत्यादि पठिताः धातवः इति नोक्तं। वा इति तत्रापि विशिष्टः धातुः। वा is not the second dhatu in the dhatu patha, it occurs somewhere in the adadigana. It is not even the first dhatu in the adadigana. Some say bhu is representative of the bhadigana and va is representative of the adadigana, etc. That is true, but still va iti adadigane api prathamah dhatuh na. So why did he take va specifically? Because it is an ambiguous case. Va iti dhaturapi asti adhatuh vikalparthakah api asti. अतः तत्र वा इति विशिष्य निर्देशः क्रियावचनत्वं बोधयितुम् एव इति सिद्धान्तः। अतः भुवादयो धातवः इति प्रामाण्येन इति सूत्रप्रामाण्येनापि क्रियावचनः धातुः इत्युक्ते भावनावाच्या इत्येव किल अर्थः। स एव अर्थः साक्षात् पाणिनिना इव उक्तः इति प्रतिपादितम्। Akaram means a mine, a gold mine. So Mahabhashyam, yes, in all these texts usually Akara refers to Bhashya. Many times Akara, Bhashya with Kayyata is referred to as the Akara, that is the source. Akara is the source of the mine. So Bhashya is our pramana for everything. Nanu astu kriyavachakatve sati ganapathitatvam dhatutvam. So now the Mimamsakas come down a step. Okay,
तदपि स्थापयन्तु क्रियावचनवाचकत्वे सति गणपठितत्वं धातुत्वम् इति अङ्गीकुर्मः किन्तु क्रिया नाम किम् सो भवन्तः वदन्ति क्रिया नाम व्यापारः इति वयं वदामः क्रिया च धात्वर्थः एव न व्यापारः सो क्रिया नाम का क्रियते निष्पाद्यते इति क्रिया इति व्युत्पत्त्या क्रिया नाम फलम् इति ते vadanti. So they argue. This one, I mean, almost appears like the sake, saying something for the sake of argument. यतोहि क्रिया शब्दस्य अर्थः अत्यन्तं प्रसिद्धः व्यापारः इत्यर्थे एव प्रयोगः तथापि क्रियते नाम निष्पाद्यते इति क्रिया इति व्युत्पत्त्या क्रिया इत्यनेन फलमेव उच्यते तथा च क्रियावाचकत्वं नाम धातुत्वं नाम धात्वर्थ फलवाचकत्वं so that which expresses the dhatvartha which is only phala tadeva dhatutvam kriya च धात्वर्थः एव क्रिया नाम का धात्वर्थः क्रिया इति स च धात्वर्थः फलमात्रं न तु व्यापारः क्रिया च धात्वर्थ एव न व्यापारः इति आशंकां समाधत्ते एवञ्च मीमांसकाः वदन्ति एवञ्च फलमात्रवाचकानां पचादीनां धातुसंज्ञा सिद्ध्यति एवञ्च क्रियावाचकत्वे सति गणपठितत्वम् इति भवतु किन्तु तत्र क्रियाशब्देन फलं धात्वर्थः यत् फलं तदेव उच्यते तथा च तेषां धातुसंज्ञा अपि सिद्ध्यति भावनायाः वाच्यत्वं तु न सिद्ध्यति इति पूर्वपक्षः ननु अस्तु क्रियावाचकत्वे सति गणपठितत्वं धातुत्वं क्रिया च धात्वर्थ एव न व्यापारः इति आशंकां समाधत्ते अग्रिमकारिका धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्य संशयस्पष्टः तस्मादस्तु यथाकरम् धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्य संशयस्पष्टः तस्मात् यथाकरम् अस्तु कः अर्थः किमुच्यते भवद्भिः क्रियात्वं नाम धात्वर्थत्वं धात्वर्थः फलं तदेव क्रिया इत्युच्यते क्रियात्वं नाम धात्वर्थत्वम् अतः क्रियात्वं नाम किं क्रिया नाम का इति ज्ञातुं धात्वर्थः ज्ञातव्यः अस्तु धात्वर्थः कः धातुः नाम कः क्रियावाचकत्वे सति भ्वादिगणपठितत्वं धातुत्वम् इत्युच्यते अतः धातुत्वं ज्ञातुं क्रियायाः ज्ञानम् अपेक्षितं क्रियां ज्ञातुं धात्वर्थस्य ज्ञानम् अपेक्षितम् इति अन्योन्याश्रयः भवति सो यू आर क्रिएटिंग अन्योन्य संशय स्पष्टः तदेव उच्यते यदि क्रियात्वं धात्वर्थत्वमेव क्रियात्वम् इति यदि उच्यते तर्हि धातुत्वग्रहे नाम धातुत्वस्य बोधे धातुत्वं नाम किम् इति ज्ञातुं तदर्थत्वरूप क्रियात्वग्रहः धात्वर्थत्वरूप क्रियायाः ज्ञानम् अपेक्षितं क्रियात्वग्रहे च तदवच्छिन्नवाचकत्वघटितधातुत्वग्रहः धातुत्वं किम् इति ज्ञातुं धातुत्वग्रहे सति धातुत्वं यदा ज्ञायते तदा तदर्थत्वरूप क्रियात्वग्रहः धात्वर्थः क्रिया नाम का इति ज्ञायते ग्रहः इत्यनेन अत्र बोधः इत्यर्थः यदा धातुत्वं किम् इति अवगम्यते अथवा बुध्यते तदा धात्वर्थत्वरूप क्रियात्वम् अवगम्यते क्रियात्वग्रहे च क्रियात्वं यदा अवगम्यते तदा तदवच्छिन्नवाचकत्वघटितधातुत्वग्रहः तदवच्छिन्नं नाम क्रियात्वावच्छिन्नवाचकत्वं क्रियावाचकत्वं किल क्रियावाचकत्वं नाम क्रियात्वावच्छिन्ना क्रिया तद्वाचकत्वं धातुत्वम् अतः तदवच्छिन्नवाचकत्वघटितधातुत्वग्रहः अर्थात् धातुत्वे अवगते क्रियात्वं किम् इति ज्ञायते क्रियात्वे अवगते धातुत्वं किम् इति ज्ञायते इति अन्योन्याश्रयः इति ग्रहपदं पूरयित्वा व्याख्येयम् सो द अन्योन्य संशय इस् इन् अंडर्स्टैंडिंग not in just being okay धातुत्वं क्रियात्वं भवतु क्रियात्वं धातुत्वं भवतु इति चेत् तत्र उच्यते अन्योन्याश्रयः कुत्र बाधकः इति चेत् अन्योन्याश्रयस्य उत्पत्तौ ज्ञप्तौ वा प्रतिबन्धकत्व अभ्युपगमेन अन्योन्याश्रयः दोषः
So Anyonyashraya is a dosha which is accepted across all shastras. Kaha doshaha? Parasparasmad utpattehe pratibandhakaha. You cannot say that A is born from B and B is born from A. So that is Anyonyashraya. Utpattehe. Parasparasmad utpattehe. So if you are saying A is born from B and B is born from A, that is dosha because Anyonyashraya. So Anyonyashraya being originating from each other is a dosha. Or parasparasmat jnanasya, understanding due to each other. So if you understand A, you understand B. If you understand B, you understand A. Ityasti chet saha anyonyashrayah doshaha natu kevalam sthitihi. So why he says is grahapadam purayitva vyakhyayam. So if you are just stating that A exists and B exists, if A exists then B exists, if B exists then A exists, so their existence might be mutually requiring each other. That is not a dosha. So anyonyashraya is not a dosha. Parasparasya sthitehe. So if you are saying A exists when B exists or B exists when A exists, so parasparam ashritya sthitihi asti chet doshah na. So two things can be mutually they can exist with mutual dependence, but they cannot be generated with mutual dependence, or they cannot be understood with mutual dependence. Clear? Anyonyashraya is a dosha only when the anyonyashraya is for the utpatti or for jnana, not for sthiti. So there can be two things which exist depending on each other. But if you are saying something, two things are born out of each other, it is a dosha. If you are saying two things are understood through each other, then it is a dosha, not just sthiti. So similarly here, you say dhatvarthatvam is kriyatvam and kriyatvam is dhatvarthatvam. Upayoho yadi sthitihi parasparashrayena uchyate, tarhi tatra doshaha na. But atra tatha na. Avagamane dhatvartham क्रियात्वं नाम किम् इति अवगन्तुं धातुत्वम् अवगन्तव्यम्. धातुत्वस्य अवगमने क्रियात्वस्य अवगमनम् अपेक्षितम् इत्यतः दोषः. अत एव ग्रहपदं पूरयित्वा व्याख्येयम्. ग्रहः नाम बोधः, ज्ञानं परस्पराश्रयमस्ति, अत एव दोषः इति कौण्डभट्टेन प्रतिपाद्यते. धातुत्वग्रहे, धातुत्वस्य अवगमने अथवा बोधे तदर्थत्वरूपक्रियात्वग्रहः. यदा धातुत्वं बुध्यते तदैव क्रियात्वं बुध्यते. यदा क्रियात्वं बुध्यते क्रियात्वग्रहे च धातुत्वग्रहः, तदा धातुत्वं बुध्यते इति अन्योन्याश्रयः इति ग्रहपदं पूरयित्वा व्याख्येयम्. ग्रहः नाम ज्ञानम्, अवबोधः इति. यथा श्रुते नो चेत् धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं क्रियार्थता चेत् को दोषः? अस्तु, परस्पराश्रयत्वेन स्थितिः अस्तु इति स्यात्. अत एव ग्रहपदं पूरयित्वा व्याख्येयम्. यथा श्रुते च अन्योन्याश्रयस्य उत्पत्तौ ज्ञप्तौ वा प्रतिबन्धकत्व अभ्युपगमेन असङ्गत्यापत्तेः. So अन्योन्याश्रय is a pratibandhaka not for sthiti, only for utpatti or for gyapti. Gyapti is jnana. So anyonyashraya is dosha or pratibandhaka for mutual generation or for mutual understanding, not for mutual existence. Atra tu paraspara jnanasya प्रतिबंधकम अन्योन्याश्रयः. अत एव धात्वर्थत्वं क्रियात्वम् इति अंगीकर्तुं न शक्यते. It's very similar to the अन्योन्याश्रय we see in halantyam and adirantyena saheta. If you remember the Siddhanta Kaumudi, the first sutra, where you say hal, hali antyam, hal, antyam hal. Now the final hal is called it. Okay, so there to understand hal, you need to understand what is adirantyena saheta. But in adirantyena saheta, to understand it, you need to understand halantyam. So tatrapi paraspara jnane अन्योन्याश्रयः प्रतिबन्धकं भवति. अत एव हलन्त्यम् इत्यस्य आवृत्तिः क्रियते.
क्लियर स्पष्टम अस्तु न च सो एवम् उक्तं धात्वर्थत्वं क्रियात्वं चेत् धातुत्वं च क्रियार्थता अन्योन्य संशय स्पष्टः तस्मादस्तु यथाकरम् अतः यथाकरं नाम क्रियावचनत्वे सति भादिगणपठितत्वम् इत्युच्यते तत्र क्रिया नाम व्यापारः एव न च धात्वर्थत्वम् इति न च अन्यतमत्वं धातुत्वं भूवादयः इत्यस्य वैयर्थ्यापत्तेः इत्यभिप्रेत्य आह अस्तु तस्माद् अस्तु यथाकरम् इति किमुच्यते अन्यतमत्वं धातुत्वम् इति क्रियात्वं नाम धात्वर्थत्वम् इत्युच्यते तत्र धात्वर्थः नाम कः धातुः नाम क्रियावाचकत्वे सति भादिगणपठितत्वं धातुत्वम् इति मास्तु तदैव किल अन्योन्याश्रयः so for kriyatva you are defining using dhatu and dhatu you are defining using kriya so tadaiva अन्योन्य संशयः अतः तन्मास्तु अपितु यावन्तः धातुपद व्यवहार्याः तदन्यतमत्वम् so this is something which Mimamsakas use often so pariganana okay so ये ये धातुत्वेन इष्टाः तान् सर्वान् परिगणय्य तेषु ये अन्तर्भूताः ते धातवः तदर्थत्वम् एव क्रियात्वम् इत्युक्त्वा इदानीं क्रियावचकनत्वे सति भादिगणपठितत्वम् इति अग्रे गच्छामः इति चेत् न भूवादयः इत्यस्य वैयर्थ्यापत्तेः तर्हि भुवादयो धातवः इति किमर्थं वक्तव्यम् if it is possible to do to just simply list everything that is a dhatu तर्हि भुवादयो धातवः इति सूत्रं वा किमर्थम् एवं परिगणनेनैव धातुत्वं सिद्ध्यति किल so that is what he was trying to portray earlier केवलं गणपाठेन just by listing you cannot decide what is a dhatu तत्रैव यावादीनाम् अतिप्रसङ्गः अतः अन्यतमत्वं धातुत्वं भुवादयः इत्यस्य वैयर्थ्यापत्तेः तदा तु भुवादयः इति न वक्तव्यमेव भूवा आदयः इति वापदमपि उक्त्वा तत्र आदिशब्दयोः व्यवस्था प्रकारवाचिनोः एकशेषः इत्यादि सर्वं किमर्थम् if it is possible to list the dhatus without ambiguity so why would you even try to define a dhatu at all अतः भुवादयः इत्यस्य वैयर्थ्यापत्तेः इत्यभिप्रेत्याः अस्तु इति तस्मादस्तु यथाकरम् किमस्ति आकरे व्यापारसन्तानः क्रिया so kriya is a collection of vyaparas तद्वाचकत्वे सति गणपठितत्वं धातुत्वम् इत्येव धातोः लक्षणं वक्तव्यम् ननु सत्तादीन् फलांशान् अन्यतमत्वेन आदाय तद्वाचकत्वे सति गणपठितत्वं लक्षणम् उच्यताम् धात्वर्थत्वात् तेषां क्रियाशब्देन व्यवहारः भाष्यादौ कृतः अपि उपपत्स्यते इति चेत् न सो इदानीम् अन्यथा वादं कुर्वन्ति किमुक्तं क्रियात्वं नाम धात्वर्थत्वम् इत्युक्तं तत्र धातूनां परिगणनं न शक्यते तदन्यतमत्वं धातुत्वम् इति धातूनां परिगणनं कृत्वा तेषु अन्तर्भूतः धातुः इति वक्तुं न शक्यते अस्तु तर्हि फलांशानां परिगणनं कुर्मः सत्तादीन् फलांशान् अन्यतमत्वेन आदाय so we will just list the phala of all the dhatus तद्वाचकत्वे सति गणपठितत्वं लक्षणं नाम क्रियावाचकत्वं नाम सत्तादि अन्यतम फलवाचकत्वे सति गणपठितत्वं धातुत्वम् इति लक्षणं वदामः न तु क्रियावाचकत्वे सति गणपठितत्वम् इत्येव तत्र क्रियाशब्दस्य व्यापारसन्तानः इत्यर्थः न अपि तु सत्ताद्यन्यतमं फलम् इत्यर्थः क्रियाशब्दस्य क्रियते इति क्रिया इति निष्पत्त्या सत्तादीनि फलानि वदामः तेषु अन्यतमफलवाचकत्वे सति गणपठितत्वं धातुत्वम् इति वदामः तर्हि भाष्यादौ क्रियाशब्देन कथं व्यवहारः वादिगणपठितत्वं
तदेव सत्ताद्यन्यतमफलवाचकत्वे सति भादिगणपठितत्वं धातुत्वम् अन्योन्याश्रयः नास्ति बिकास् यु आर् नाट् डिफैनिङ्ग् क्रिया यूसिङ्ग् द धातु अतः अन्योन्याश्रयः नास्ति धातोः फलमात्रवाचकत्वमपि उपपद्यते तदेव मीमांसकैः इष्यते फलमात्रं वदति धातुः न तु भावनाम् इति एवं सर्वं सम्पन्नम् तर्हि क्रियाशब्देन व्यवहारः कथं भाष्ये कृतः धात्वर्थत्वात् फलस्यैव क्रियाशब्देन व्यवहारः धात्वर्थः फलं क्रियते इति क्रिया इति निष्पत्त्या फलस्यैव क्रियाशब्देन व्यवहारः भाष्ये कृतः इति मीमांसकानां पूर्वपक्षः इति चेत् ननु सत्तादीन् फलांशान् अन्यतमत्वेन आदाय तद्वाचकत्वे सति गणपठितत्वं लक्षणं धातोः लक्षणम् इति उच्यताम् धात्वर्थत्वात् तेषां फलानां क्रियाशब्देन व्यवहारः भाष्यादौ कृतः अपि उपपत्स्यते इति चेत् न कुतः अन्यतममध्ये विकल्पस्यापि विकल्पयति इति प्रयोगानुसारात् प्रवेश आवश्यकत्वेन तदर्थके वा इत्यव्यये उक्तरीत्या गणपठितत्वसत्त्वेन अतिव्याप्तेः इति एवमपि न शक्यते विकल्पयति इति प्रयोगः अस्ति तस्य फलं किं विकल्पः अतः यदा सत्तादीनि फलानि परिगण्यन्ते तत्र विकल्पस्यापि परिगणनम् अपेक्षितम् इदानीं विकल्पवाचकत्वे सति गणपठितत्वं धातुत्वम् इत्युक्ते वा इति अव्ययस्य अपि धातुत्वं स्यात् यतोहि तस्य विकल्पार्थकत्वम् अस्ति व्यापारार्थकत्वं नास्ति विकल्पार्थकत्वं विकल्परूपं यत् फलं तदर्थकत्वम् अस्ति गणपठितत्वमपि अस्ति तर्हि धातुत्वं स्यात् इति अतिव्याप्तिः अन्यतममध्ये विकल्पस्यापि विकल्पयति इति प्रयोगानुसारात् प्रवेशावश्यकत्वेन तदर्थके वा इत्यव्यये उक्तरीत्या गणपठितत्वसत्त्वेन अतिव्याप्तेः इति अतः फलानां परिगणनेन धातुत्वमपि न सिद्ध्यति क्रियावाचकत्वे सति क्रियावाचकत्वे सति भादिगणपठितत्वं धातुत्वं तत्र क्रियाशब्दश्च व्यापारस्यैव वाचकः एवञ्च भावना धात्वर्थः इति सूत्रकारेण स्पष्टमुच्यते इति वैयाकरणसिद्धान्तः so we will stop here any questions प्रश्नाः सन्ति वा Question Prashnaha, what is pravesha avashyakata? So in the list of phala, they're saying you will list out all the phalas and then we will say one of them. I mean, whichever expresses one of these phalas is a kriya, that itself is kriya vachaka. So tatra vikalpaha iti phalam api praveshaniyam. So you should also include the phala called vikalpa. So it's just giving one example. So vikalpa as a phala should be included in that list of phalas. So when it is included, it goes to va. Since va also means vikalpa and is in the gana, it could be called a dhatu. Swamiji? Yeah. I just wonder, in the dhatu pata, we read the anubandha along with the dhatu, isn't it? Yeah. Don't we consider this in this explanation? For example, vati and other things. Va does not have an anubandha. That is a speciality. Va is a niranubandhaka dhatu, like bhu. Both bhu and va are niranubandhakas. So if an anubandha is there, it could be an identifier, definitely. But in this case, it's not. So, any other questions?
So, कारिकाः पठामः. फणिभाषितभाष्याब्धेः शब्दकौस्तुभ उद्धृतः तत्र निर्णीत एवार्थः संक्षेपेणेह कथ्यते. फलव्यापारयोर्धातुराश्रयेतु तिङस्मृताः. फले प्रधानं व्यापारस्तिङर्थस्तु विशेषणम्. फलव्यापारयोस्तत्र फले तङ्यक्चिणादयः व्यापारे शप्ष्णमाद्यास्तु द्योतयन्त्याश्रयान्वयम्. उत्सर्गोऽयं कर्मकर्तृविषयादौ विपर्ययात्. तस्माद्यथोचितं ज्ञेयं द्योतकत्वं यथागमम्. व्यापारो भावना सैवोत्पादना सैव च क्रिया. कृण्यो कर्मकतापत्तेर्न हि यत्नोऽर्थ इष्यते. किन्तूत्पादनमेवातः कर्मवत्स्याद्यगाद्यपि. कर्मकर्तर्यन्यथा तु न भवेत् तदृशेरिव. निर्वर्त्ये च विकार्ये च कर्मवद्भाव इष्यते. न तु प्राप्ये कर्मणीति सिद्धान्तोऽत्र व्यवस्थितः. तस्मात् करोतिर्धातोः स्याद्व्याख्यानन्नत्वसौतिङाम्. पक्ववान् कृतवान् पाकं किं कृतं पक्वमित्यपि. किं कार्यं पचनीयं चेत्यादि दृष्टं हि कृत्स्वपि. किञ्च क्रियावाचकतां विना धातुत्वमेव न. सर्वनामाव्ययादीनां यावादीनां प्रसङ्गतः न हि तत्पाठमात्रेण युक्तमित्याकरे स्फुटम्. धात्वर्थत्वं क्रियात्वं चेद्धातुत्वं च क्रियार्थता. अन्योन्यसंशयस्पष्टस्तस्मादस्तु यथाकरम्. अस्त्यादावपि धर्म्यंशे भाव्येऽस्त्येव हि भावना. अन्यत्राशेषभावात्तु सा तथा न प्रकाशते. फलव्यापारयोरेकनिष्ठतायामकर्मकः धातुस्तयोर्धर्मिभेदे सकर्मक उदाहृतः. आख्यातशब्दे भागाभ्यां साध्यसाधनरूपता प्रकल्पिता यथा शास्त्रे सघन्यादिष्वपि क्रमः. साध्यत्वेन क्रिया तत्र धातुरूपनिबन्धना. सिद्धभावस्तु यस्तस्याः सघन्यादिनिबन्धनः. संबोधनान्तं कृत्वोऽर्थाः कारकं प्रथमोऽवतिः. धातुसम्बन्धाधिकारनिष्पन्नमसमस्तनन्य. तथा यस्य च भावेन षष्ठी चेत्युदितं द्वयं. साधुत्वमष्टकस्यास्य क्रिययैवावधार्यताम्. यदि पक्षेऽपि वत्यर्थः कारकञ्चनन्यादिषु अन्वेति त्यज्यतां तर्हि चतुर्थ्या स्पृहि कल्पना. अविग्रहागतादिस्था यथा ग्रामादिकर्मभिः क्रिया सम्बध्यते तद्वत् कृतपूर्व्यादिषु स्थिता. कृत्वोऽर्थाः क्त्वातुमुन्वत्स्युः इति चेत् सन्ति हि क्वचित्. अतिप्रसङ्गो नोद्भाव्योऽभिधानस्य समाश्रयात्. भेद्यभेदकसम्बन्धोपाधिभेदनिबन्धनं. साधुत्वं तदभावेऽपि बोधो नेह निवार्यते. श्रीलक्ष्मीरमणं नौमि गौरीरमणरूपिणं. स्फोटरूपं यतः सर्वं जगदेतद्विवर्तते. So we have crossed the halfway mark. So we have finished the 11th karika. So 10 more karikas in the prakarana. Okay. So we will see in the next class, Thursday, same time. Dhanyavada.